ओम श्रौत्रार्हन्ति जनैरुण्यैर्महर्षिभिर्हरिवन्तौष्टुयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तिङन्तेषु अदादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे 12 पाठः गतपाठः सम्पन्नः। अस्मिन् 12 पाठे तत्र सर्वादौ अस्माभिः आसाभुवि इति धातुगतः विशेषः पठितः। तत्रापि विशिष्य लङि उक्तं यत् श्नसोरल्लोपस्य आभियत्वेन असिद्धत्वात् आट् आस्ताम् आसन् स्यात् भूयात् अभूत् इत्यादीनि रूपाणि साधितानि। ततः सिचः अस्तेश्च विद्यमानत्वेन विशेषणात् ईट् न इति च कश्चन सिद्धान्तः तत्र उक्तः। ततः उपसर्गप्रादुर्भ्यामस्तिर्यच् परः इति सूत्रान्तरम् अस्माभिः पठितम्। सूत्रस्य अर्थः दृष्टः। उपसर्गेण प्रादुसश्च परस्यास्तेः सस्य शः स्यात् यकारे अचि च परे इति। अतः निष्यात् प्रादुष्यात् निषन्ति प्रादुष्यन्ति इत्यादीनि रूपाणि दृष्टानि। तत्र मन्ये गतपाठे तत्र प्रत्युदाहरणमत्र द्रष्टुं व्यस्मार्षं यच् परः किम् अभिस्तः। अत्र अस् धातोः सकारः यच् परः नास्ति। परतः यजपि परतः तत्र यकारोऽपि नास्ति, अजपि नास्ति, तकारः अस्ति। स्तः इत्यत्र तकारः अस्ति, अतः षत्वं न भवति इति भावः। अस्तु। ततः मृजूषशुद्धौ इति धातुः अस्माभिः पठितः। तत्र मृजेर्वृद्धिः इति सूत्रं पठितं। मृजेः इकः वृद्धिः स्यात् धातुप्रत्यये परे इति तस्य अर्थः दृष्टः। वार्तिकं तु त्यजातौ वेष्यते इति वार्तिकमपि अत्र पठितम्। एतत् सूत्रनियामकमेव। ततः व्रश्च इत्यादिना तत्र षत्वं भवति इत्युक्तं। मार्ष्टिः मृष्टः मृजन्ति मार्जन्ति ममार्च ममार्चतुः ममृजतुः ममार्जित ममार्ष्ट मार्जिता मार्ष्टा मृद्धि अमार्ट अमार्जम् अमार्जीत् अमार्क्षीत् इत्यादीनि सर्वाणि अपि रूपाणि एतद्धातोः अस्माभिः उक्तानि पठितानि साधितानि वा। ततः रुदिर अश्रुविमोचने इति धातुः पठितः। तत्र विशेषाः कतिपयैः सूत्रैः अस्माभिः पठिताः। रुदादिभ्यः सार्वधातुके इति। रुद स्वपश्वस अन् जक्ष एभ्यः वलादेः सार्वधातुकस्य इट् स्यात् इति अस्य सूत्रस्य अर्थः दृष्टः। रोदिति रुदितः हौ परत्वाद् इति धित्वन्न रुदिः इति सर्वाणि रूपाणि इमानि नाम लोट्लकारे विशेषसहितानि दृष्टानि। ततः लङि कश्चन विशेषः दृष्टः द्वाभ्यां सूत्राभ्यां रुदश्च पञ्चभ्यः इत्येकं। तत्र हलादेः पितः सार्वधातुकस्य अपृक्तस्य ईट् स्यादिति तस्य अर्थः दृष्टः। ततः अड्गार्ग्यकालवयोः इति सूत्रं पठितम्। अस्यापि अयमेव अर्थः, परन्तु एतेन ईट् इति न अट् इति विधीयते। निमित्तानि अन्यानि सर्वाणि गतसूत्रे यानि उक्तानि तान्येव। ततश्च अरोदीत् अरोदत् अरुदिताम् अरुदन् अरोदीः अरोदः अरोदम् इत्यादीनि उदाहरणानि दृष्टानि। कश्चन सिद्धान्तः अपि पठितः। प्रकृतिप्रत्ययविशेषापेक्षाभ्याम् अडीड्भ्याम् अन्तरङ्गत्वात् यासुटु रुद्यात् अरुदत् अरोदीत् इत्यादीनि रूपाणि साधितानि
लृङ्लकारस्यापि रूपाणि, लृङ्लकारान्तानि सर्वाण्यपि रूपाणि अत्र अस्माभिः दृष्टानि साधितानि इति। रुदिर्धातोः विशेषः दृष्टः, किञ्च गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थं पठिताः। ननु लिङ्स्तिपि यासुडं बाधित्वा परत्वात् अड्गार्ग्यकारवयोः इति रुदश्च पञ्चभ्यः इति च अडीटौ स्यातामित्यतः आह प्रकृतिप्रत्ययेति हलादिपित्सार्वधातुकापृक्तापेक्षत्वाच्च इत्यपि ज्ञेयम्। लुङि इरितो वा इत्यङ् पक्षे आह अरुददिति अनभावपक्षे त्वाः अरोदीदिति अस्ति सिजः इति ईट् रुदश्च पञ्चभ्यः इति तु नेह प्रवर्तते सिजा व्यवहितत्वात् इति एतावत्पर्यन्तश्च भागः व्याख्यायाः अस्माभिः तत्र पठितः। अधुना तावत् अयं च अस्माकं क्रमे 12 पाठः अदादिप्रकरणस्य प्रवृत्तः। अधुना तावत् अस्माकं क्रमे अदादिप्रकरणस्यास्य 13 पाठः अग्रे आरब्धो भवति। 13 अस्मिन् पाठे तत्र अस्माभिः अग्रिमः धातुः पठनीयः वर्तते। स च धातुः भवति निष्वपशये। निष्वपशये इति शयनार्थे निष्वप इति धातुः भवति इति। सम्यक् रुदादिभ्यः सार्वधातुकेति स्मर्तव्यम्। तत्र कथयति व्याख्याता क्षोपदेशोऽयम् इत्यस्यापि इति संज्ञा भवति। किञ्च श्वप् इत्यत्र यः षकारः वर्तते सः धातोः आरम्भे भवति। धात्वादेशः सः इति तत्र उपतिष्ठते। सम्यक्। ततः कथयति आर्धधातुके अनिट्। आर्धधातुके परतः अयं धातुः अनिट् भवति इति कथयन् अस्ति। अस्तु, तत्र स्वपितीति इति कथयति। कथं सिद्धिः? नी इत्यस्य इति संज्ञा भवति, तस्य फलं भिन्नं भवति। नीतः क्तः इत्यादीनां विधानं। धात्वादेशः सः स्वप् इति अवशिष्यते, एवं खलु। स्वपति इडागमः केन? रुदादिभ्यः सार्वधातुके। यतोहि रुदादिषु अयं द्वितीयः धातुः। एवं श्वस् आगमिष्यति तस्य श्वसिति, अन् आगमिष्यति तस्य अनिति, जक्ष आगमिष्यति तस्य जक्षिति इत्यादीनि रूपाणि अस्माभिः साधयिष्यन्ते। कथयति स्वपितीति रुदादिभ्यः इति इट् इति कथयति। तदेव। अतः प्रथमपुरुषस्य एकवचने स्वपिति, द्विवचने स्वपितः, बहुवचने स्वपन्ति, एवं खलु। यतोहि अन्तादेशात् परं तस्य वलादित्वं न तिष्ठति। अतः स्वपन्ति इत्येव व्याख्याता कथयति। स्वपन्ति मध्यमपुरुषस्य अपि रूपाणि कथयति। स्वपिषि, स्वपिथः, स्वपिथ, स्वपिमि, स्वपिवः, स्वपिमः इति। ततः कथयति सुष्वाप। इदं रूपं लिटः भवति, लिट्लकारस्य भवति। स्वप् इति धातुः वर्तते किल। तत्र कथयति द्वित्वे लिट्यभ्यासस्योभयेषाम् इति सम्प्रसारणे पूर्वरूपे लिट्यभ्यासस्योभयेषाम् इति सम्प्रसारणं क्रियते खलु। अतः स्वप् इति खलु धातुः भवति। वकारस्य उकारः इति सम्प्रसारणाच्यते पूर्वरूपे। तर्हि
तत्र परन्तु द्वित्वानन्तरं खलु इदं सर्वं वा न वा? तर्हि नाम अभ्यासस्य सम्प्रसारणं लिट्यभ्यासस्योभयेषां। तर्हि पूर्वरूपं कृत्वा हलादिशेषं च कृत्वा सु स्वप् व्याख्याता कथयति पूर्वरूपे आदेशसकारत्वात् षत्वमिति भावः। केन? आदेशप्रत्यययोः इत्यनेन। अतः सु वृद्धिश्च भवति सु श्वाप् वृद्धिगेन अतोपधायाः एवं खलु। सुश्वाप सुश्वाप इति रूपं सिद्धं भवति। द्विवचने रूपं मूले प्रदत्तं सुषुपतुः व्याख्याता कथयति सुषुपतुरिति कथयति वचिस्वपि यजाजनाङ्किति सम्प्रसारणे कृते द्वित्वादीति भावना द्वित्वादीनि कार्याणि भवन्ति इति भावः। सम्यक्। ततः कथयति सुषुपुः इत्यभिज्ञेयम् इति। बहुवचने इदं रूपं सुषुपुः। मध्यमपुरुषस्य एकवचने कथयति सुष्वपिथ सुष्वप्थ इति रूपद्वयं। कथयति भारद्वाजनियमात् थरिवेड् इति भावः। ऋतो भारद्वाजः इत्यादि मतम् अस्माभिः पूर्वं विस्तरेण पठितं खलु भ्वादौ। कथयति थलिवेड् इति भावः। अतः रूपद्वयम्। इटः पक्षे सुष्वपिथ, इडभावपक्षे सुष्वप्थ इति। द्विवचने सुषुपथुः, बहुवचने सुषुपा इति भवति। उत्तमपुरुषस्य एकवचने अणौत्तमो वा इत्यपि स्मर्तव्यम्। अतः सुष्वाप सुष्वप। द्विवचने सुषुपिव, बहुवचने सुषुपिम इति इति इमानि रूपाणि भवन्ति। सम्यक्। अधुना अग्रिमः यः लकारः तस्यापि रूपाणि स्वप्ता स्वप्तारो स्वप्तारः इत्यादीनि वक्ष्यन्ते। परन्तु ततः पूर्वं षत्वविशेषः कश्चन अत्र उच्यमानः वर्तते। सम्यक्। तत्र अग्रे सूत्रं किञ्चन पठ्यते। तस्य इङ्गितं करोति व्याख्याता सुविनिर्दुर्भ्यः। मूले पश्यामश्चेत् सुविनिर्दुर्भ्यः सुपि सूतिसमाः इत्यस्ति सूत्रम्। तत्र सुविनिर्दुर्भ्यः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। सुपि सूतिसमाः इति प्रथमा विभक्तिः भवति। तत्र सुश्च विश्च निर्च दुर्च सुविनिर्दुरः तेभ्यः सुविनिर्दुर्भ्यः इत्येवं विग्रहः उच्यते। सम्यक्। अपि च सुपि सूतिसमाः सुपिश्च सूतिश्च समश्च सुपि सूतिसमाः अत्रापि इतरेतरयोगद्वन्द्वसमासः वर्तते। समीचीनं भवतु। ततः किं कथयति कृतसम्प्रसारणस्य स्वपधातोः सुपीत्यनेन ग्रहणं। समीचीनं वा न वा? एवं खलु। अग्रे कथयति सुतीत्यनेन सूतिशब्दः सूतिशब्दः कृदन्तो गृह्यते। सम इत्यनेनापि समशब्दस्य ग्रहणं षष्ठ्यर्थे प्रथमा का सुपि सूतिसमाः इत्यत्र या प्रथमा वर्तते सा षष्ठ्यर्थे वर्तते इति भावः। सम्यक्। अग्रे कथयति सहे साडस्सः इत्यतः सः इति षष्ठ्यन्तम् अनुवर्तते। सम्यक्। मूर्धन्य इत्यधिकृतं तदाह एभ्यः सुप्यादेरिति सूत्रार्थः सावधानं द्रष्टव्यः। किमुक्तम्? एभ्यः सुप्यादेः सस्य षः स्यात्। एवं खलु। केभ्यः? सुविनिर्दुर्भ्यः
सुप्यादयः नाम सुप्यादयः ये परिगणिताः तेषां सकारस्य शः स्यात् षत्वं भवति इति भावः। कथयति सुषुप्तिः सुषूतिः सुषमः इत्युदाहरणानि नाम इमानि अत्र उदाहरणानि भवन्ति। एवं वीपूर्वकत्वेनापि अत्र उदाहरणानि भवेयुरेव किल। अतः सर्वाणि उदाहरणानि अत्र आदौ अस्माभिः विचारणीयानि। यद्यपि अग्रे ग्रन्थकारः कथयेदपि तथापि एकवारं काशिकां पश्यामः। तत्र सुषुप्तः विषुप्तः निषुप्तः दुःषुप्तः सूतिति स्वरूपग्रहणं सुषूतिः विषूतिः निःश्रूतिः दुःश्रूतिः समसुषमं विषमं निःशमं दुःशमम् इत्यादीनि उदाहरणानि अस्य भवन्ति। सम्यक् भवतु। नाम अग्रे किं कथयति व्याख्याता तत् पश्यामः। अत्र कृतसम्प्रसारणस्य स्वपधातोर्ग्रहणात् सुस्वप्न इत्यत्र नषत्वम् इति भाष्ये उच्यते। अन्यथा सुष्वप्न इति अनिष्टं रूपं भवति स्म। अतः कृतसम्प्रसारणस्य एव सुपि इति सम्प्रसारणं कृतसम्प्रसारणस्य निर्देशः कृतः वर्तते इका। अतः प्रकृते स्वपधातोः एव न कृतसम्प्रसारणस्य एव स्वपधातोः ग्रहणं भवति। यथा सुषुप्तिः इत्यादिषु वर्तते। अतः षत्वं न भवति इति भाष्यकारेण भाष्ये उक्तं वर्तते इति भावः। सम्यक् अग्रे कथयति नन्वेवं सति सुषुषुपतुः। तत्र लिटि अस्माभिः किं रूपं साधितं सुषुपतुः। तत्र सु इति यदि प्रयुज्यते उपसर्गत्वेन तर्हि किं रूपं भवेत् सुषुषुपतुः इत्यत्र सुपूर्वस्य स्वपधातोः कथं षत्वं वा न वा। कृतसम्प्रसारणस्य हि स्वपधातोः षत्वं वा न वा। तत्र यदि स्वप अतुस् इति स्थिते पूर्वं द्वित्वे कृते पश्चात् वचिसुपयादिनाङ्किति इति सम्प्रसारणं तदा हलादिशेषे उत्तरखण्डस्य एव वचिसुपयजादिनाङ्किति सम्प्रसारणं न तु अभ्यासस्य। एवं खलु। अतुसः कितः उत्तरखण्डव्यवहितत्वात् न सम्प्रसारणे सम्प्रसारणम् इति निषेधाच्च। इदानीम् एकैकोऽपि विषयः अत्र पङ्क्तिशः सर्वमपि पक्षं पुरस्कृत्य श्रोतव्यः अवधानेन। यतोहि अग्रिमा पङ्क्तिः तदैव अवगन्तुं शक्यते। एवं खलु। कथयति ततश्च ससुप अतुस् इत्यत्र पूर्वखण्डस्य कृतसम्प्रसारणत्वाभावात् कथं षत्वम् उत्तरखण्डस्य च सु इत्युपसर्गात् अव्यवहितपरत्वाभावात् कथमनेन षत्वम् इणकवर्गाभ्यां परत्वात् अनेन आदेशप्रत्ययोः इत्यस्य अपि उत्तरखण्डे अप्रवृत्तेः। यदि तु परत्वात् पूर्वं सम्प्रसारणे कृते पश्चात् द्वित्वं तर्हि सुप् इत्यस्य द्वित्वप्रवृत्तेः प्रागेव षत्वम् इति वक्तव्यं। तत्तु न युज्यते। पूर्वं धातुः साधनेन युज्यते पश्चादुपसर्गेण इति परिभाषया। एषा पूर्वं पठिता अस्माभिः परिभाषा। सु इति उपसर्गसम्बन्धस्य द्वित्वात् प्राक् अप्रवृत्तेः तथा च कृतसम्प्रसारणस्य अकृतषत्वस्य सुप् इत्यस्य द्वित्वे उत्तरखण्डस्य एव आदेशप्रत्ययोः इति षत्वं स्यात् न तु पूर्वखण्डस्य सात्पदाद्योः इति निषेधात्। कृते हलादिशेषे सु इति पूर्वखण्डस्य सुब्रूपत्वाभावेन सुविनिर्दुर्भ्यः इत्यस्य अप्रवृत्तिः इत्यस्यापि अप्रवृत्तिः न च एकदेशविकृतस्य अनन्यत्वं शङ्क्यम्। एवमपि अभ्यासस्य अनर्थकत्वेन अर्थपदग्रहणपरिभाषया षत्वस्य तत्र अप्राप्तेः तस्मादिह सुषुषुपतुः इत्यत्र पूर्वखण्डे षत्वं दुरुपपादम् इत्याशङ्क्याः किमाह समाधानं कथयति। पूर्वं धातुः इत्यादिना मूले पश्यन्तु। पूर्वं धातुः उपसर्गेण युज्यते इति कश्चन सिद्धान्तः अस्य अग्रेपि अपेक्षा भविष्यति। सम्यक्। अतः सर्वेपि पूर्वपक्षाः
सर्वाः अपि अनिष्टताः आदौ सम्यक् अवगन्तव्याः समस्याः, तदनन्तरम् एषा पङ्क्तिः अत्र सुष्ठुतया अवगता भवति। सम्यक् कथयति लक्ष्यानुरोधात् इह पूर्वं धातुः उपसर्गेण युज्यते, पश्चात् साधनेन इत्याश्रीयते, ततश्च द्वित्वात् प्रागेव परत्वात् सम्प्रसारणे सति सुप् इत्यस्य सु इत्युपसर्गपूर्वकत्वमादाय षत्वे च कृते सति पुनः प्रसङ्गविज्ञानात् शुप् इत्यस्य कृतषत्वस्य द्वित्वे सति खण्डद्वयेऽपि षकारश्रवणं निर्बाधम् इति भावः। अतः सुषुषुपतुः इति रूपम् इत्थं सिद्ध्यति। कथयति तदुक्तं भाष्ये शुपिभूतो द्विरुच्यते इति। ननु कृतषत्वस्य इदानीम् अग्रे एषः विचारः सम्पन्नः, परन्तु अत्र इतोपि विचारः अस्ति। अतः उच्यते किमुच्यते, ननु कृतषत्वस्य कथं द्वित्वं, द्वित्वे कर्तव्ये षत्वस्य असिद्धत्वात् इत्यतः आह पूर्वत्रासिद्धीयम् इति मूले पश्यन्तु। आदौ सा पङ्क्तिः सम्पन्ना खलु पूर्वं, मूले किमुक्तं, पूर्वं धातुः उपसर्गेण युज्यते, कितिरिटि परत्वात् सम्प्रसारणे षत्वे च कृते द्वित्वं पूर्वत्रासिद्धीयमधुर्वचने। इदानीं पश्यन्तु अत्र पुनः पूर्वपक्षः नाम अवतरणिका पठनीया। ननु कृतषत्वस्य कथं द्वित्वं, द्वित्वे कृतव्ये षत्वस्य असिद्धत्वात् इत्यत आह पूर्वत्रासिद्धीयमिति मूले उक्तं पूर्वत्रासिद्धीयमधिर्वचने। नाम द्विर्वचने पूर्वत्रासिद्धीयम् इति न, एवं खलु। ततः अग्रे कथयति, ननु तर्हि सुषुष्वाप इत्यत्र पूर्वखण्डे षत्वं श्रूयेत इत्यत आह पितित्विति। पिति तु द्वित्वे अभ्यासस्य सम्प्रसारणम् इत्युक्तं खलु। अपि च किम् उक्तं, षत्वस्य असिद्धत्वात् ततः पूर्वं हरादिशेषः नित्यत्वात् च। व्याख्याता किं कथयति पश्यामः। पिदिणलिकित्वाभावात् वचिसुबीजादिनाङ्कितित्यस्य अप्रवृत्तौ कृते द्वित्वे लिट्यभ्यासस्य उभयेषामिति पूर्वखण्डस्य सम्प्रसारणं। सुप् स्वप् अ इति स्थिते सुविनिर्दुर्भ्यः प्रादुर्भ्यां नैव तथैव खलु। सुविनिर्दुर्भ्यः सुपिसूतिसमाः, एवं खलु। इति षत्वस्य असिद्धत्वात् हरादिशेष इत्यर्थः। नित्यत्वाच्च कथयति कृते अकृते षत्वे हरादिशेषस्य प्राप्तेरिति भावः, एवं खलु। तत इति मूले किमुक्तं, ततः सुपिरूपाभावान्नशः इति। हरादिशेषोत्तरं सु इत्यस्यैव स्थित्या सुप् इति रूपस्य अभावान्नशः इत्यर्थः। कथयति एकदेशविकृतत्वात् अनन्यत्वेऽपि अभ्यासस्य अर्थवत्वाभावान्नशः इति द्रष्टव्यम् इति। षत्वं पुरस्कृत्य सुषुषुपतुः सुषुषुपुः अपि च तत्र बहुवचने किं रूपं स्यात्, सुषुषुपुः इत्यादिषु रूपेषु कश्चन विशेषः अत्र उक्तः। सम्यक्। इदानीम् अग्रिमः लकारः अत्र उच्यते। किमुच्यते, स्वप्ता इति। लुट् लकारस्य इदम् एकं क्रियापदं व्याख्यात्रा उक्तं वर्तते। तर्हि अन्यानि रूपाणि अत्र सरलानि एव। स्वप्ता स्वप्तारौ स्वप्तारः, स्वप्तासि स्वप्तास्थः स्वप्तास्था, स्वप्तास्मि स्वप्तास्वः स्वप्तास्मः इति लुटः इमानि रूपाणि। लृटः एकं रूपम् अग्रे कथयति व्याख्याता, स्वप्स्यति, स्वप्स्यति स्वप्स्यतः स्वप्स्यन्ति स्वप्स्यसि स्वप्स्यथः स्वप्स्यथः, स्वप्स्यामि स्वप्स्यावः स्वप्स्यामः इति। ततः अग्रे लोट् लकारः भवति। तत्र समग्रमपि लोट् लकारं पठन्नस्ति व्याख्याता।
स्वपितु स्वपितात् स्वपितां स्वपन्तु स्वपिः स्वपितात् स्वपितं स्वपिता स्वपानि स्वपाव स्वपाम इति इति लोटी इमानि रूपाणि भवन्ति। ततः अग्रे क्रमः अस्ति लङः। कथयति लङ्याः अस्वपीत् इति मूले पश्यामः। मूले तत्र सुसुष्वाप सुस्वप्ता इति उक्त्वा तदनन्तरम् अस्वपीत् अस्वपत् इति लुङः तत्र लङः रूपद्वयम् उक्तं वर्तते। अस्वपीत् नाम तदेव रुदश्च पञ्चभ्यः अड्गार्ग्यकालवयोः तदेव कथयन्नस्ति व्याख्याता। रुदश्च पञ्चभ्यः इति ईटि अड्गार्ग्यकालवयोः इत्यटिच रूपे कथयति अन्यानि रुदिवद्रूपाणि नाम रुदिर इति धातुवत् रूपाणि अत्र भवन्ति। तर्हि कथं लङि अन्यानि रूपाणि? प्रथमपुरुषस्य द्विवचने अस्वपितां, बहुवचने अस्वपन्, मध्यमपुरुषे अस्वपीः अस्वपः अस्वपितम् अस्वपिता अस्वपम् अस्वपिम अस्वपिव अस्वपिम इति इमानि रूपाणि भवन्ति। ततः विधिलिङ्लकारे स्वप्यात् स्वप्यास्तां स्वप्युः नैव स्वप्यात् स्वप्यातां स्वप्युः स्वप्याः स्वप्यातं स्वप्याता स्वप्यां स्वप्याव स्वप्याम। ततः आशीर्लिङ्गि सुप्यात् सुप्यास्तं सुप्यासुः सुप्याः सुप्यास्तं सुप्यास्त सुप्यासं सुप्यास्व सुप्यास्म। व्याख्याता कथयति लिङ्याः सुप्यादिति अस्तु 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 कथयति वचिस्वपि यजादिनां किति इति सम्प्रसारणमिति भावः। एवं खलु कथयति सुविनिर्दुर्भ्यः इति षत्वं मत्वा आह सुषुप्यात् इति सम्यक् अस्तु। आशीर्लिङ्गः रूपाणि अस्माभिः उक्तानि। लुङि रूपाणि कथं भवन्ति तत् द्रष्टव्यम्। व्याख्याता कथयति अस्वाप्सीदिति मूले उक्तं खलु अस्वाप्सीत् इति कथयति अनिट्कत्वान्नसिज्लोप इति भावः। एवं खलु अतः अस्वाप्सीत् अस्वाप्ताम् अस्वाप्सुः अस्वाप्सीः अस्वाप्तम् अस्वाप्त अस्वाप्सम् अस्वाप्स्व अस्वाप्स्म। एवं खलु इमानि लुङः रूपाणि। ततः लृङः अग्रे रूपाणि अस्वप्स्यत् अस्वप्स्यताम् अस्वप्स्यन् अस्वप्स्यः अस्वप्स्यतम् अस्वप्स्यत अस्वप्स्यम् अस्वप्स्याव अस्वप्स्याम इति इमानि अत्र रूपाणि भवन्ति। सम्यक्। ततः अग्रिमः धातुः अधुना पठनीयः वर्तते। ञष्वप् इति धातोः रूपाणां विशेषः एतावानेव भवति यश्च अस्माभिः पठितः। अग्रे धातुः भवति श्वसप्राणन इति व्याख्याता कथयति। मूले उक्तं खलु श्वसप्राणने। एवं खलु तत्र कथयति वलाद्यार्थधातुके सेडयम् वलादि आर्धधातुके परतः अयं सेड् भवति। सार्वधातुके वलादु रुदादिभ्यः इति इट् इति। सम्यक्। तत्र लटः एकं रूपं प्रदत्तं वर्तते मूले श्वसिति इति। श्वसिति कथं रूपाणि? श्वसिति श्वसितः श्वसन्ति श्वसिषि श्वसितः श्वसितः श्वसिमि श्वसिवः श्वसिमः।
ततः लिट्लकारः भवति। अस्य मूले अथवा व्याख्यायां रूपाणि न दत्तानि सन्ति, अस्माभिरेव वक्तव्यानि। शश्वास शश्वसतुः शश्वसुः, शश्वसितः शश्वसतुः शश्वसा, शश्वास शश्वस, शश्वसिव शश्वसिम। ततः लुट्लकारः अग्रे भवति। श्वसिता श्वसितारौ श्वसितारः, श्वसितासि श्वसितास्थः श्वसितास्था, श्वसितास्मि श्वसितास्वः श्वसितास्मः। ततः लृटि। श्वसिष्यति श्वसिष्यतः श्वसिष्यन्ति, श्वसिष्यसि श्वसिष्यथः श्वसिष्यथ, श्वसिष्यामि श्वसिष्यावः श्वसिष्यामः। सम्यक्। कथं लोटिरूपाणि? श्वसितु श्वसितात् श्वसितां श्वसन्तु, श्वसिः श्वसितात् श्वसितं श्वसिता, श्वसानि श्वसाव श्वसाम। सम्यक्। ततः अग्रे लङ्लकारः भवति। तत्र मूले तावत् लुटः श्वसिता इति रूपं दत्तमस्ति, लङि उच्यते। व्याख्याता कथयति लङस्तिपि रुदश्च एवं रुदश्च सार्वधातुके, एवं खलु सूत्रं? नैव, रुदश्च पञ्चभ्यः इति ईटम् अडगार्ग्यगालवस्य इति अटञ्जमत्वा आह अश्वसीत् अश्वसदिति, एवं किल? तर्हि कथं रूपाणि? अश्वसीत् अश्वसत् अश्वसिताम् अश्वसन् अश्वसः अश्वसीः अश्वसितम् अश्वसिता अश्वसम् अश्वसिव अश्वसिम इति एवं लङि रूपाणि भवन्ति। व्याख्याता कथयति विद्याशीर्लिङोः श्वस्यात् इति सिद्धवत् कृत्य आह श्वस्या श्वस्याताम्। तत्र विधिलिङ्गकारे श्वस्यात्, मूलक्नमूलं श्वस्यात् इति, श्वस्यात् श्वस्यातां श्वस्यातां श्वस्युः, श्वस्याः श्वस्यातं श्वस्यात श्वस्यां श्वस्याव श्वस्याम, एवं खलु? ततः आशीर्लिङ्लकारे मूले उक्तमस्ति श्वस्यातां श्वस्यास्ताम् इति। अतः श्वस्यास्तां श्वस्यासुः नैव, श्वस्यात् श्वस्यास्तां श्वस्यासुः, श्वस्याः श्वस्यास्तं श्वस्यास्ता श्वस्यासं श्वस्यास्व श्वस्यास्म इति इमानि रूपाणि आशीर्लिङ्लकारे भवन्ति। सम्यक्। ततः अग्रे रूपं भवति आनाचयति। नैव नाम इमानि रूपाणि अस्माभिः आशीर्लिङ्लकारे साधितानि खलु। इदानीं लुङ्लकारः अग्रे भवति। तत्र मूले कथयति हन्यन्तक्षणश्वसजागरणिष्वेदिताम् इति न वृद्धिः, अतः अश्वसीत् इत्येव भवति। अश्वसीत् अश्वसिष्टाम् अश्वसिषुः, अश्वसीः अश्वसिष्टम् अश्वसिष्टा, अश्वसिषम् अश्वसिष्व अश्वसिष्म इति इमानि रूपाणि भवन्ति। ततः अग्रे लृङ्लकारः भवति। तत्र अश्वसिष्यत् अश्वसिष्यताम् अश्वसिष्यन् अश्वसिष्यः अश्वसिष्यतम् अश्वसिष्यत अश्वसिष्यम् अश्वसिष्याव अश्वसिष्याम इति श्वसप्राणने इत्यस्य धातोः तत्रापि अकर्मकस्य
अस्य धातोः इमानि रूपाणि अस्माभिः दृष्टानि। अधुना तत्र अग्रिमः धातुः अस्माभिः पठ्यते। सप्तत्युत्तरसहस्रतमः धातुः भवति अग्रे आना च। तत्र च इति किं धातोः अर्थो वा इति चेत् तथा न। चकारग्रहणेन इतः प्राक् यः अर्थः चर्चितः तस्मिन् अर्थे आन इत्यपि धातुः भवति इति भावः। तत्र व्याख्याता कथयति आनधातुरपि प्राणने वर्तते इत्यर्थः। यदा श्वसधातुः प्राणनार्थे भवति तद्वद् अयम् अण इति धातुरपि प्राणनार्थे एव भवति, प्राणने अर्थे भवति। कथयति सेडयं नाम अयं धातुः सेट् वर्तते खलु। अग्रे कथयति सार्वधातुके अपि वलादौ रुदादिभ्यः सार्वधातुः इति इट् एवं खलु। अतः किं रूपं भवति अनिति। मूले प्रदत्तम् अस्ति रूपं किम् अनिति इति। तर्हि अन्यानि रूपाणि कथमत्र भवेयुः इति चेत् तत्र अनिति अनितः अनन्ति, अनिषि अनिथः अनिथः, अनिमि अनिवः अनिमः। सम्यक्। ततः अग्रे लिट् लकारः भवति। तस्य एकं रूपं मूले प्रदत्तं वर्तते आन। व्याख्यात्रा तद्विषये चर्चा न कृता, प्रायः विशेषाभावात्। सः लङि एव लङः एव चर्चामग्रे कुर्वन्नस्ति भवतु नाम। अग्रे एवं लिटः आन इति रूपं दत्तं खलु। तर्हि अन्यानि रूपाणि कथम् आन आनतुः आनुः, आनिथ आनथुः आन, आन आनिव आनिम इत्येवं रीत्या। ततः लुट् लकारः अग्रे भवति। अनिता अनितारो अनितारः, अनितासि अनितास्थः अनितास्थ, अनितास्मि अनितास्वः अनितास्मः। सम्यक्। लुटः अनन्तरं लिट् लकारः अनिष्यति अनिष्यतः अनिष्यन्ति, अनिष्यसि अनिष्यतः अनिष्यतः, अनिष्यामि अनिष्यावः अनिष्यामः। सम्यक्। ततः लोट् लकारः अनितु अनितात् अनिताम् अनन्तु, अनिः अनितात् अनितम् अनितः, अनानि अनाव अनाम इति लोटि। लङ्लकारे व्याख्याता कथयति लङि ईडटौ मत्वा आह। नाम लङ्लकारे अत्र ईडागमोऽपि भवति हृदश्च पञ्चभ्यः, अपि च अड्गारिककालवस्य इति अडपि भवति। अतः आनीत् आनत् इति एवं खलु। नाम रूपद्वयं प्रथमपुरुषस्य एकवचने रूपद्वयं भवति तत्र। तदेव आनीत् आनत् उभयथापि रूपं शक्यते इति उच्यमानं वर्तते। द्विवचने आनि आनितां, बहुवचने आनन्। अजादिः खलु धातुः, अतः आडागमः न विस्मर्तव्यः। आनीः आनः, आनितम् आनित, आनम् आनिव आनिम इति तत्र लङ्लकारस्य इमानि क्रियापदानि भवन्ति। समीचीनं। ततः अग्रिमेषु अपि लकारेषु सकृदत्र रूपाणि वदामः। तत्र
लङः रूपाणि एतावता अस्माभिः दृष्टानि वर्तन्ते। ततश्च अग्रे लकारः भवति विधिलिङ् लकारः। मूले तावत् अग्रे णत्वचर्चा वर्तते, अतः वयं सर्वस्यापि लकारस्य रूपाणि अत्र वदामः। तत्र विधिलिङ्गि अन्यात् अन्यास्ताम् अन्योः, अन्याः अन्यातं क्षन्तव्यः, अन्यात् अन्याताम् अन्युः, अन्याः अन्यातम् अन्यात, अन्याम् अन्याव अन्याम, एवं खलु। ततः आशीलिङ्गलकारः अन्यात् अन्यास्ताम् अन्यासुः, अन्याः अन्यास्तम् अन्यास्त, अन्यासम् अन्यासु अन्यास्म। ततः लुङ्लकारः आनीत आनिष्टाम् आनिषुः, आनीः आनीत, आनीः आनिष्टम् आनिष्ट, आनिषम् आनिष्व आनिष्म। लृङ्लकारे तु आनिष्यत आनिष्यताम् आनिष्यन् आनिष्यः आनिष्यतम् आनिष्यत, आनिष्यम् आनिष्याव आनिष्याम इति। समीचीनं। तर्हि इमानि रूपाणि अनप्राणने इति धातोः भवन्ति। सम्यक्। इदानीम् एतद्धातुसम्बद्धं विशेषं किञ्चन अग्रिमसूत्रद्वारा वयम् अधुना पठामः। अनितेः इत्यस्ति अग्रे। अनितेः इति सूत्रे एकमेव पदं भवति, षष्ठीविभक्तेः एकवचनान्तम् इदं पदं भवति। तत्र व्याख्याता कथयति रसाभ्यां नोणः इत्यनुवर्तते, नाम रसाभ्यां नोणः समानपदे इत्यतः रसाभ्यां नोणः इत्यनयोः इति एतेषां पदानाम् अनुवर्तनं भवति। अग्रे कथयति उपसर्गादसमासेऽपि इत्यतः उपसर्गादि कथयति तदाह उपसर्गस्थात् इति कथयति। उपसर्गस्थात् निमित्तात् परस्य अनितेर्नस्य णः स्यात् इति। प्राणिति इति साधितं रूपं। व्याख्याता कथयति भिन्नपदस्थत्वात् अप्राप्तौ वचनं खलु। अतः तत्र प्राणिति इति रूपम् अणत्वयुक्तं भवति इति तावानेव विशेषः अत्र वर्तते। समीचीनम्। अन्यानि तु रूपाणि अस्य नाम अनप्राणने इति धातोः अस्माभिः सुष्ठुतया उक्तानि एव इति। ततः अग्रे किं कथयति जक्षधातुः इति। अस्माभिः अनधातोः तु सर्वाणि रूपाणि उक्तान्येव, जक्षधातोः विषये उच्यमानं वर्तते। अपि च रुदादिभ्यः सार्वधातुके इत्यत्र रुद् स्वप् श्वप् अन् जक्ष एते पञ्चधातवः भवन्ति। येषु जक्ष इति अन्यतमः धातुः कश्चन वर्तते। अत्र जक्षधातुः सेट् इति कथयति। जक्षभक्षहसनयोः भक्षार्थे हसनार्थे च अयं धातुः भवति। कथयति वलादौ सार्वधातुके अपि रुदादिभ्यः इति सेट्। एवं खलु। कथयति अदभ्यस्तात्, नाम अग्रिमं सूत्रमत्र उच्यते। जक्षति इति रूपम् अस्माभिः साधनीयं वर्तते।
लट् लकारे, परन्तु तदर्थं काचित् व्यवस्था आदौ या क्रियमाणा अस्ति ग्रन्थकारेण सापि श्रोतव्या, अवगन्तव्या किल। तत्र जक्षधातोः जक्षिति जक्षितः इति रूपद्वयम् उक्तं वर्तते। जक्षिति जक्षितः, ततः परतः एव इदं सूत्रं खलु आरभ्यते, किम् अदभ्यस्तात् इति। कथं छेदः, पदच्छेदः कथम्, अत् इति प्रथमान्तम्, अभ्यस्तात् इति पञ्चम्यन्तं, पञ्चमी विभक्तेः एकवचनान्तं भवति। झस्येति मूलोक्तं खलु, झस्य अत् स्यात्, तर्हि झोन्तः इत्यतस्तदनुवृत्तेरिति भावः इति, एवं खलु। अतः तत्र जक्षति इति रूपं भवति बहुवचने, एकवचने किं जक्षिति, द्विवचने जक्षितः, बहुवचने जक्षति इति प्रयोगः भवति। इति कश्चन विशेषः जक्षधातुसन्दर्भे अस्माभिः अत्र श्रुतः, पठितो वा। सम्यक् व्याख्याता कथयति, जक्षित्यादेः षट् इति अभ्यस्तसंज्ञेति भावः, तेन अभ्यस्तसंज्ञा क्रियते। तत्र जक्षिति जक्षितः जक्षति जक्षिषि जक्षिथः जक्षितः जक्षिमि जक्षिवः जक्षिमः इति इमानि रूपाणि अत्र सिद्धानि भवन्ति। ततः लटः इदं रूपम्, अग्रिमेषु लकारेषु अपि इमानि रूपाणि साधनीयानि सन्ति। तत्र लिटः रूपाणि कथं भवति, जजक्ष जजक्षतुः जजक्षुः, जजक्षिथः जजक्षथुः जजक्ष जजक्ष जजक्षिव जजक्षिम, एवं खलु। तदनन्तरं परस्मैपदी विशेषः परस्मैपदिनः विशेषः उच्यमानः वर्तते, नैव क्षन्तव्यः। लिट्लकारस्य रूपाणि उक्तानि खलु, लुट्लकारस्य रूपाणि अधुना वक्तव्यानि सन्ति। लिटः कानि रूपाणि उक्तानि, जजक्ष जजक्षतुः जजक्षुः इत्यादीनि। सम्यक्। ततः अग्रे भवति लकारः, लुट्लकारः, जक्षिता जक्षितारौ जक्षितारः जक्षितासि जक्षितास्थः जक्षितास्थ जक्षितास्मि जक्षितास्वः जक्षितास्मः इति। ततः अग्रे लुट् लृट्लकारः भवति, जक्षिष्यति जक्षिष्यतः जक्षिष्यन्ति जक्षिष्यसि जक्षिष्यथः जक्षिष्यथः जक्षिष्यामि जक्षिष्यावः जक्षिष्यामः। ततः लोट् लकारः अग्रे भवति, जक्षितु जक्षितात् जक्षितां जक्षन्तु जक्षतु अदभ्यस्तात्, जक्षिः जक्षितात् जक्षितं जक्षिता जक्षाणि जक्षाव जक्षाम। सम्यक्। ततः अनन्तरं लङ्लकारः भवति, अजक्षत् अजक्षीत् अजक्षिताम् अजक्षुः अजक्षीः अजक्षः अजक्षितम् अजक्षिता अजक्षम् अजक्षिव अजक्षिम। तत्र व्याख्याता कथयन्नस्ति, व्याख्याता किमपि कथयन्नस्ति वा, अदभ्यस्तादिति तु उक्तम्। अदभ्यस्तात् इति सूत्रस्य अर्थः तु दृष्टः किल, झस्य अत् स्यात्, अन्तापवादः, अन्तादेशस्य अपवादः जक्षति। व्याख्यायाम् अस्माभिः न पठितं, पठामः। कथयति झस्येति झोन्तः इत्यतस्तदनुवृत्तेरिति भावः, जक्षति इति जक्षित्यादिषड् इति अभ्यस्तसंज्ञेति भावः, नङस्तिवि
ईडटोः अस्तु अस्तु लङि एषः कथयन्नस्ति खलु आं तर्हि लङः रूपाणि उच्यमानानि सन्ति अजक्षीत् अजक्षत् इति सिद्धपदकृत्याः सिजभ्यस्तु विदुभ्यश्च एवं खलु इति झेर्जुस् अजक्षुः अतः अजक्षत् अजक्षीत् अजक्षिताम् अजक्षुः इति प्रथमपुरुषः कस्मिन् लकारे लङ्लकारे मध्यमपुरुषे अजक्षीः अजक्षः अजक्षितम् अजक्षिता उत्तमपुरुषे अजक्षम् अजक्षिव अजक्षिम ततः तदेव अत्र एतद्विषये एव उक्तं सिजभ्यस्तु विदिभ्यश्च इत्यनेन झेर्जुस् भवति अजक्षुः इति रूपं सिद्धं भवति ततः अग्रे विधिलिङ्लकारः भवति लङः अनन्तरं व्याख्याता कथयति सिजभ्यस्तेति आदेशापवादो जुसु अन्तस्थादिरिति अस्तु सः भिन्नः विषयः आम् अग्रे लकारः आशीलिङ्लकारः भवति नैव विधिलिङ्लकारे कथं रूपाणि जक्ष्यात् जक्ष्यातां जक्षिहुः जक्ष्याः जक्ष्यातं जक्ष्यात जक्ष्यां जक्ष्याप जक्ष्याम ततः आशीलिङ्लकारे जक्ष्यात् जक्ष्यास्तां जक्ष्यासुः जक्ष्याः जक्ष्यास्तं जक्ष्यास्त जक्ष्यासं जक्ष्यास्व जक्ष्यास्म ततः लुङ्लकारः भवति अग्रे अजक्षीत् अजक्षिष्टाम् अजक्षिषुः अजक्षीः अजक्षिष्टम् अजक्षिष्ट अजक्षिषम् अजक्षिष्व अजक्षिष्म इति लुङ् ततः लृङ्लकारः अजक्षिष्यत् अजक्षिष्यताम् अजक्षिष्यन् अजक्षिष्यः अजक्षिष्यतम् अजक्षिष्यत अजक्षिष्यम् अजक्षिष्याव अजक्षिष्याम इति जक्ष भक्षहसनयोः इति अर्थे विद्यमानस्य अस्य धातोः रूपाणि इमानि भवन्ति ततः अन्तस्थादिरिति तालव्य मूले पश्यामः अयम् अन्तस्थादिः इति उज्ज्वलदत्तो बभ्राम इति नाम उज्ज्वलदत्तः इत्याख्यः कश्चन वर्तते उज्ज्वलदत्त आचार्यः नाम अयं धातुः शकारादिः वर्तते व्याख्याता कथयति तालव्यान्तास्थादिः इत्यर्थः बभ्रामेति कुतः कथयति जक्षन् क्रीडन् रममाणः इति उपनिषदि चतुर्थ तृतीयादित्वस्य निर्विवादत्वाद् इति भावः नाम अयं शकारान्तः नास्ति शक्ष इति नास्ति परन्तु जक्ष इत्येव वर्तते इति भावः अतः सः भ्रमं प्राप्तवान् कः उज्ज्वलदत्ताचार्यः तर्हि भट्टोजिदीक्षितसमकालीनो वा अथवा ततोपि प्राक्तनः कश्चन वैयाकरणः स्यात् उज्ज्वलदत्तः इति अतः तस्य किञ्चन खण्डनम् अत्र कृतं वर्तते भ्रान्तोऽसि त्वम् इति अत्र वक्तुमिष्यते अग्रे उच्यते रुदादयः पञ्चगताः रुदादयः पञ्च आसन् खलु एते रुद स्वप श्वस अन जक्ष इति अपि च एतत्सम्बद्धः विशेषोऽपि आसीत् रुदश्च पञ्चभ्यः इति अड्गारयारवयोः इति च तेऽपि विशेषाः अधुना अग्रे न भविष्यति एतद्धातुं यावदेव एते केचन विशेषाः अस्माभिः दृष्टाः ते अत्र अस्माभिः ते नाम तत्सम्बन्धीनि रूपाणि अपि उक्तानि अग्रे उच्यते जागृधातुः ऋकारान्तः स्येत् इति उच्यते खलु मूले किं
जागृनिद्राक्षये निद्राक्षयार्थे अयं धातुः भवति कः जागृ इति एवं खलु। अतः प्रकृते रूपाणि साधनीयानि सन्ति। किं कथयति जागृधातु ऋकारान्तः सेट् नाम ऋदित् नास्ति परन्तु ऋकारान्तः अस्ति इति बुद्धौ स्थापनीयम्। जागर्तीति प्रथमपुरुषस्य एकवचने इदं रूपं भवति जागृ इति धातोः। सम्यक् कथयति जागर्ति इत्यत्र व्युत्पत्तिं कथयति व्याख्याता। तिपि शपोलुकि ऋकारस्य गुणे रपरत्वं ऋकारस्य गुणे सति रपरत्वं भवति इति भावः। ततः जागृत इति ङित्वा न गुणः ङित्वं भवति तसः अतः गुणः न भवति। जाग्रति कः विशेषः कथयति जक्षित्यादयः षट् इति अभ्यस्तसंज्ञायाम् अदभ्यस्तात् इति झेः अदादेशः इति जक्षित्यादयः षट् तत्र अस्य षष्ठस्य अपि ग्रहणं भवति एवं खलु। अतः झेः अदादेशः भवति अतः जाग्रति इति भवति। कथयति ङित्वादगुणनिषेधे ऋकारस्य यणिति भावः क्व जाग्रति अर्थात् प्रथमपुरुषस्य बहुवचनस्य एव अयं विषयः अस्ति उच्यमानः। ततः मध्यमपुरुषे जागर्षि जागृतः जागृथ इत्यस्ति। सम्यक्। ततः उत्तमपुरुषे जागर्मि जागृवः जागृमः इति इमानि रूपाणि भवन्ति। लिटि कश्चन विशेषः उच्यमानः वर्तते। कथयति कास्यनेकाचः आं वक्तव्यो लिटि कथयति इति नित्यम् आमि प्राप्ते आहा उषविदेत्यां वेति मूले उक्तं खलु उषविद इति आं वा उषविदजागृभ्यां नगरस्यां तत्र तस्मिन् सूत्रे जागृ इति धातुः अपि पठ्यते अतः इदमुच्यते। सम्यक्। जागरामिति नाम जागराञ्चकार कथयति आमि ऋकारस्य गुणोरपरत्वं चेति भावः अतः जागराञ्चकार जागराञ्चक्रतुः जागराञ्चक्रुः जागराञ्चकर्थ एवं खलु। जागराञ्चक्रतुः जागराञ्चक्र जागराञ्चकार जागराञ्चकर जागराञ्चकृव जागराञ्चकृम इति इमानि रूपाणि भवन्ति। सम्यक्। ततः भुवः अपि अनुप्रयोगः भविष्यति खलु। अतः जागरां बभूव जागरां बभूवतुः जागरां बभूवुः जागरां बभूविध जागरां बभूवथुः जागरां बभूव जागरां बभूव जागरां बभूविव जागरां बभूविम इति इमानि रूपाणि। असः अनुप्रयोगे जागरामास जागरामासतुः जागरामासुः जागरामासितः जागरामासथुः जागरामास जागरामास जागरामासिव जागरामासिम इति इमानि अत्र उदाहरणानि भवन्ति। सम्यक्। अन्यदपि रूपं दत्तं खलु किं जजागार इति एवं किल। तत्र किमुच्यते आमभावे आहा जजागार इति। तत्र जजागार इत्यतः अन्यानि रूपाणि वयम् अग्रिमे पाठे द्रक्ष्यामः। पाठः अत्रैव अस्माभिः उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुरिजयतेतरां
पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च अदादिप्रकरणस्य अस्य अस्माकं क्रमे एषः 13 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।